तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः श्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तस्याध्यायः सखनौ यशः सखनौ ब्रह्मवत्ससम् तथा दत्तहुंहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं कामघातहुंहिता विद्या दट्टते अदादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आदिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् विद्यदिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्तेवाद्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्तानम् विद्यदिव्यम् अदाज्ञम् बाधापूर्वरूपम् हितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्तानम् विद्यदिव्यम् अथाध्यात्मम् अतराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वा सन्तानम् इत्यध्यात्मम् इति मामघातहुंहिताः एवमेतामघातहुंहिता व्याख्याता वेदा सन्दीयते प्रजया ब्रह्मवर्चसेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्दतां ऋषभो सन्दोभ्यो सुमृता सम्बभूव अमेन्द्रो मेधया कृणोतु अमुलस्य देवधारणो भूयासं शरीरं मे विसर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया विहितः सुतं मे गोपाय आमहन्ति वितन्वाना उर्वाणासीरमात्मरः वासागुंसि मम कावस्य अन्नपाने सर्वदा ततो मे श्रियमावः सोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोजनेधानि स्वाहा श्रेयान्वत्सदोषानि स्वाहा तन्वावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रसादे निपकाकं द्वयमुदे स्वाहा यदा प्रवदायन्ति यदा माता अगज्जरम् एवं मां ब्रह्मचारिणः दादरायन्तु सर्वदा स्वाहा प्रतिमेषोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवस्सु वरिदिवा एतास्तिस्रो व्याहृदयः आसामुखस्मै तां चतुर्थीं माघासमस्य प्रवेदयते मघ इति तद्ब्रह्म सात्मा अङ्गान्यन्यादेवताः भूरिदिवा अयं लोकः भुवरित्यन्तरिक्षं सुवरित्यसौ लोकः मघ इत्यादित्यः आदित्येन वावसर्गे लोका महीयन्ते भूरिदिवाग्निः भुव इति वायुः
सुवरित्यादित्यः मघैरि चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिरीगुंसि महीयन्ते पूरिदिवासः भुवनिति सामानि सुवरिति यजो गुंसि मघैरि ब्रह्म ब्रह्मणा वाव सर्वे महीयन्ते पूरिति वै प्राणः भुवनित्यवानः सुवरिदेव्यानः मघैत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते एताश्चतश्चतुस्राः चतश्चतस्रो व्याहृदयः आयोगेन सवेद ब्रह्म सर्वे स्मै देवा बलिमावहन्ति तय एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एतत्तन इव बलं पते तेन्द्रयोनिः यत्रालोके शान्तो विवर्तते योग्यश्रीचविभवे यज्ञो प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मघ इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसत्पतिम् वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपात्म दिव्यन्तरिक्षं ज्योतिषोपान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यविभूतम् अदाध्यात्मं प्राणो ज्ञानो वान उदानः समानः चक्षुश्रोत्रं मनोवाक्तः ममाहुसर्गस्नावास्ति मध्या एतदति विषाय ऋषिरवोचत् पान्तं वायितगुं सर्वः पान्तेनैव पान्तर्गस्पृणोतीति ओमिति ब्रह्म ओमितीदगुं सर्वम् ओमित्येतदनुकृतिहत्मवाप्यो श्रावयेत् श्रावयन्ति ओमिति सामानि गायन्ति ओपुंसोमिति शस्त्राणि सपुंसन्ति ओमित्यत्मर्जुर्प्रतिगृह्णं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति उदं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च समत्यस्वाध्याय प्रवचने च समत्यस्वाध्याय प्रवचने च समत्यस्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवसारातीरः तव इति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः नर्जितपस्तर्जितमः अहमृष्टश्चिरेरिव कीर्तिभिष्टं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्मृतमस्मि द्रविणकुन्दवत्सतं सुमेधा अमृतोक्षितः इति कृतसङ्गोरेणानुवचनं वेदमनुचाचार्यो वन्दे वासिनमनुशास्ति सत्यं वद धर्मं धर स्वाध्यायान्मा प्रमतः आचार्याय प्रियन्दनमाहृत्य प्रजाधन्तुं माव्यहस्येत्सि सत्यान्न प्रमतितव्यं धर्मान्न प्रमतितव्यं कुशलान्न प्रमतितव्यं
भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुतरितानि तानि तयोपास्यानि नो इतराणि एते सात्मश्रेयागुंसो ब्राह्मणाः तेषां दयादनेन प्रस्वदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं विया देयं संविदा देयं अत यदि ते कर्म विचिकित्सा स्यात् एतत्र ब्राह्मणः संवर्धिनः युक्ता आयुक्ताः अलुप्ता धर्मकामास्युः यथा ते प्रवर्तेरन् तथा तत्र वर्तेताः अताप्याद्यादेषु एतत्र ब्राह्मणाः संवर्धिनः युक्ता आयुक्ताः अलुप्ता धर्मकामास्युः यथा ते वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदो उपनिषत् अनुशासनम् एवमुपासितव्यम् एवमुपैतदुवाक्यम् तन्नो मित्रः संवर्णः तन्नो भवत्मध्यमः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः